अथ नवग्रहस्तोत्रम् जपाकुसु सङ्काशम् काश्यपेयं महाद्युतिम् तमोरिं सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् दधि शङ्ख तुषाराभम् क्षीरोदारणव सम्भवम् नमामि शशिनं सोमं। शम्भोर्मुकुटभूषणम् धरणी गर्भ सम्भूतं विद्युत्कान्ति समप्रभम् तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानाञ्च ऋषिणाञ्च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गव प्रणमा नीलांजन सामसम रविपुत्रम यमाग्रजायातंडभूतम तम नमा शनैश्चरम अर्धकाय महावीर चंद्रादित्य विमर्दनम सिंह का गर्भ संभूतम तम राहु प्रणमा पलाश पुष्प तारकाग्रह मस्तक रौद्रम रौद्रात्मकम घोरम तमकेतुं केतुम् प्रणमाम्यहम् इति व्यासमुखोद्गीतम् यः पठेत सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणाञ्च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडा तस्कराग्नि ताः सर्वाः प्रशमम् यान्ति व्यासो ब्रूते न संशयः इति श्री व्यास विरचितम् नवग्रहस्तोत्रम् संपूर्णम्